अथ एकसप्ततितमः सर्गः। अतिकायवधः। स्वबलं व्यथितं दृष्ट्वा तुमुलं रोमहर्षणं भ्रातरं च निहतान् दृष्ट्वा शक्रतुल्यपराक्रमान्। स्वबलं व्यथितं दृष्ट्वा तुमुलं रोमहर्षणं भ्रातरं च निहतान् दृष्ट्वा शक्रतुल्यपराक्रमान्। पितृव्यौ चापि सन्दृश्य समरे सन्निदूषितौ युद्धोन्मत्तं च मत्तं च भ्रातरौ राक्षसर्षभौ। शुकोप च महातेज ब्रह्मदत्तवरो युधि अतिकायोद्रिसङ्काशो देवदानवदर्पः। स भास्करसहस्रस्य सङ्घातमिव भास्वरं रथमास्ताय शक्रारेरभिदुद्ध्रावानरान्। स विस्पार्य महच्चापं किरीटी भृष्टकुण्डलः नाम विष्ट्रायमास ननाद च महास्वनम्। तेन सिंहप्रणादेन नाम विश्रावणेन च जाशब्देन च भीमेन त्रासयामास वानरान्। ते दृष्ट्वा देहमाहात्म्यं कुम्भकर्णो यमुत्थितः भयार्ता वानराः सर्वे संश्रियन्ते परस्परम्। ते तस्य रूपमालोक्य यथा विष्णोस्त्रिविक्रमे भयाद्वानरयूथास्ते विद्रवन्ति ततस्ततः। तेऽति कायं समासाद्य वानरा मूढचेतसः शरण्यं शरणं जग्मुः लक्ष्मणाग्रजमाहवे। ततोऽतिकायं काकुत्सो रथस्थं पर्वतोपमं ददर्श धन्विनं दूराद् गर्जन्तं कालमेघवत्। स तं दृष्ट्वा महाकायं राघवस्तु विसिस्म्ये वानरान् सान्त्वयित्वाथा विभीषणमुवाचः। कोऽसौ पर्वतसङ्काशो धनुष्मान् हरिलोचनः युक्ते हयसहस्रेण विशाले स्यन्दने स्थितः। य एष निशितैः शूलैः सुतीक्ष्णैः प्रासतोमरैः अर्चिष्मद्भिर्वृतो भाति भूतैरिव महेश्वरः। कालजिह्वाप्रकाशाभिर्य एषोऽतिविराजते आवृतो रथशक्तिभिः विद्युद्भिरिवतो यदः। धनूंषि चास्य सज्जानि हेमपृष्ठानि सर्वशः शोभयन्ति रथश्रेष्ठं शक्रचापैवाम्बरम्। क एष रक्षशार्दूलो रणभूमिं विराजयन् अभ्येतिरथिनां श्रेष्ठो ऋतेनादित्यतेजसा। तृणतं मेघनिर्घ्रादं हेमपृष्ठमलङ्कृतं शतक्रतुधनुप्रख्यं धनुश्चास्य विराजते। सध्वजः सपताकश्च सानुकर्षो महारथः चतुस्समाधिसमायुक्तो मेघस्तनितनिस्वनः। विंशतिर्दशजष्टौ च तूणोऽस्य रथमास्थितोऽहं कार्मुकाणि च भीमानि जाश्च काञ्चनपिङ्गलोः। द्वौ च खड्गौ रथगतौ पार्श्वस्थौ पार्श्वशोभितौ चतुर्हस्तसंयुतौ व्यक्तहस्तदशार्तौ। रक्तकण्ठगुणो धीरो
महापर्वतसन्निभः कालः कालमहावक्रो मेघस्त इव भास्करः काञ्चनाङ्गरदाभ्यां भुजाभ्यां येष शोभते शृङ्गाभ्यामिव तुङ्गाभ्यां हिमवान् पर्वतोत्तमः कुण्डलाभ्यां तु यस्यैतद् भाति वक्रं शुभेक्षणं पुनर्वस्वन्तरगतं पूर्णबिम्बमिवैन्दवम् आचक्ष्वमे महाबाहो त्वमेनं राक्षसोत्तमं यं दृष्ट्वा वानराः सर्वे भयार्ता विद्रुता दिशः सपृष्टो राजपुत्रेण रामेणामिततेजसा आचचक्षे महातेज राघवाय विभीषणः दशग्रीवो महातेज राजा वैश्रवणानुजः भीमकर्मा महोत्साहो रावणो राक्षसाधिपः तस्यासीद्वीर्यवान् पुत्रो रावणप्रतिमोरणे वृद्धसेवी श्रुतिधरः सर्वास्त्रविदुषाम्बरः अश्वपृष्ठे रथे नागे खड्गे धनुषिकर्षणे भेदे सान्त्वे च दाने च नये मन्त्रे च सम्मतः यस्य बाहू समाश्रित्य लङ्कावसतिर्भया तनयं धान्यमालिन्या अतिकायमिदं विदुः एते नाराधितो ब्रह्म तपसा भावितात्मनाम् अस्त्राणि चाप्यवाप्तानि रिपभश्च पराजितोऽहम् सुरासुरैरवध्यत्वं दत्तमस्मै स्वयंभुवा एतश्च कवचं दिव्यं रथश्चैषोर्कभास्वरः एतेन शतशो देवान् दानवाश्च पराजितोऽहं रक्षितानि च रक्षांसि यक्षाश्चापि निषूदितोऽहम् वज्रं विट्टम्भितं येन बाणैरिन्द्रस्य धीमतः पाशः सलिलराजस्य रणे प्रतिहतस्तथा एषोऽतिकायो बलवान् राक्षसानाम् अतर्षभः रावणस्य सुतो धीमान् देवदानवदर्पः तदस्मिन् क्रियतां यत्नः क्षिप्रं पुरुषपुङ्गवां पुरा वानरसैन्यानि खयं नयति सायकैः ततोऽतिकायो बलवान् प्रविश्य हरिवाहिनीं विस्पारयामास धनुर्ननाद च पुनः पुनः तं भीमवपुषं दृष्ट्वा रतस्थं रथिनाम्बरम् अविपेतुर्महात्मानो ये प्रधानावनौकसः कुमुदो मैन्दो नीलः शरभयेव च पादपैर्गिरिशृङ्गैश्च युगपत्समभिद्रवन् तेषां वृक्षां च शैलांश्च शरैः काञ्चनभूषणैः अतिकायो महातेजात् छिच्छेदास्त्रविदाम्बरः तांश्चैव सर्वान् सहरेन् शरैः सर्वायसैर्बली विव्यादाभिमुखान् सङ्ख्ये भीमकायो निशाचरः तेर्दिता बाणवर्षेण भग्नगात्राः प्लवङ्गमोऽहं न शेकुरतिकायस्य प्रतिकर्तुं महारणे तत्सैन्यं मरिवीराणां त्रासयामास राक्षसः मृगयूथमिव क्रुद्धो हरिर्यौवनदर्पितः स राक्षसेन्द्रो हरिसैन्यमध्ये नायुध्यमानं निजघान किञ्चित् उपेत्य रामं स धनुः कलापि सगर्भितं वाक्यमिदं बभाषे
रते स्थितोऽहं शरचापपाणिन् न प्राकृतं कंचन योधयामि यश्चास्ति कश्चिद्व्यवसाययुक्तो ददातु मे क्षिप्रमिहाद्य युद्धम् तत्तस्य वाक्यं ब्रुवतो निशम्य शुकोपसौमित्रिरमित्रहन्ता अमृष्यमाणश्च समुत्पपात जग्राह चापञ्च ततः समयित्वा क्रुद्धः सौमित्रिरुत्पत्त्या तूणदाक्षिप्य सायकं पुरस्तादतिकायस्य विचकर्ष महद्दनुः पूरयन् समहीं शैलान् आकाशं सागरं दिशः याशब्दो लक्ष्मणस्योग्रत् त्रासयन् रजनीचरान् सौमित्रेश्चापनिर्घोषं श्रुत्वा प्रतिभयं तदा विसिस्मिये महातेज राक्षसेन्द्रात्मजो बली अथातिकायः कुपितो दृष्ट्वा लक्ष्मणमुत्थितम् आदाय निशितं बाणम् इदं वचनमब्रवीत् बालस्त्वमसि सौमित्रे विक्रमेष्वविचक्षणः गच्छ किं कालसदृशं मां योधयितुमिच्छसि न हि मद्बाहुसृष्टानाम् अस्त्राणां किमवानपि सोढुमुत्सहते वेगम् अन्तरिक्षमतो मही सुखप्रसुप्तं कालाग्निं निबोधयितुमिच्छसे यस्य चापं निवर्तस्व मा प्राणान् जहि मद्गतः अथवा त्वं प्रतिष्ठब्धो न निवर्तितुमिच्छसे तिष्ठ प्राणान् परित्यज्य गमिष्यसि यमक्षयम् पश्य मे निशितान् बाणान् हरिदर्पनिषोदनान् ईश्वरायुधसङ्काशां तप्तकाञ्चनभूषणान् एष ते सर्पसङ्काशो बाणः पास्यति शोणितं मृगराजैव क्रुद्धो नागराजस्य शोणितम् इत्येवमुक्त्वा संक्रुद्धः शरं धनुषि सन्दधे कृत्वातिकायस्य वचस्तरोषं सगर्भितं संयति राजपुत्रः स सञ्चुकोपातिबलो मनस्वी उवाच वाक्यञ्च ततो महार्तम् न वाक्यमात्रेण भवान् प्रधानो न कथनात् सत्पुरुषा भवन्ति मयि स्थिते धन्विनि बाणपाणौ निदर्शयस्यात्मबलं दुदात्मन् कर्मणा सूचयात्मानं न विकथितुमर्हसि पौरुषेण तु यो युक्तः स तु शूरयितस्मृतः सर्वायुधसमायुक्तो धन्वी त्वं रतमास्थितः शरैर्वा यदि वाप्यस्त्रैः दर्शयस्व पराक्रमम् ततः शिरस्ते निशितैः पातयिष्याम्यहं शरैः मारुतः कालसम्पक्वं वृन्तात् तालफलं यथा अद्य ते मामका बाणा तप्तकाञ्चनभूषणाः पास्यन्ति रुधिरं गात्राद् बाणशल्यान्तरोत्थितम् बालोऽयमिति विज्ञाय न मावज्ञातुमर्हसि बालो वा यदि वा वृद्धो मृत्युं जानीहि संयुगे बालेन विष्णुना लोका त्रयः क्रान्तास्त्रिविक्रमैः इत्येवमुक्ता संक्रुद्धः शरान् धनुषि सन्दधे लक्ष्मणस्य वचः श्रुत्वा हेतुमत्परमार्थवत् अतिकायः प्रचुक्रोधः बाणं चोत्तममाददे ततो विद्याधरा भूता देवा दैत्या महर्षयः गुह्यकाश्च महात्मानः
तद्युद्धं द्रष्टुमागमन् ततोऽतिकायः कुपितां चापमारोप्य सायकं लक्ष्मणाय प्रतिक्षेपां संक्षिपन्निव चाम्बरम् तमापतन्तं निशितं शरमाशीविशोपमम् अर्धचन्द्रेण चिच्छेदां लक्ष्मणः परवीरः तं निकृत्तं शरं दृष्ट्वा कृतभोगमिवोरगम् अतिकायो भृशं क्रुद्धः पञ्चबाणान् समाददे तान् शरान् सम्प्रचिक्षेपां लक्ष्मणाय निशाचरः तान् प्राप्तान् शरैस्तीक्ष्णैः छिच्चेद भरतानुजः स तान् छित्त्वा शरैस्तीक्ष्णैः लक्ष्मणः परवीरः आददे निशितं बाणं ज्वलन्तमिव तेजसा तमादाय धनुश्रेष्ठे योजयामास लक्ष्मणः विचकर्ष च वेगेन विससर्ज च वीर्यवान् पूर्णायतविसृष्टेन शरेण नतपर्वणा ललाटे राक्षसश्रेष्ठम् आजघाना स वीर्यवान् स ललाटे शरो बग्धं तत्बीभत्स्य रक्षसः ददृशे शोणितेनाक्तः पन्नगेन्द्र इवाचले राक्षसः प्रचकम्पे च लक्ष्मणेषु प्रपीडितः रुद्रबाणहतं घोरं यथा त्रिपुरगोपुरम् चिन्तयामास चाश्वस्य विमृश्य च महाबलः साधुबाणनिपातेन श्लाघनीयोऽसि मे रिपुः विधायैवं विनम्यास्यं नियम्य च भुजावुभौ सरतोपस्तमास्ताय रथेन प्रचचारः एकं त्रीन् पञ्चसप्तेति सायकान् राक्षसर्षभः आददे सन्दधे चापि विचकर्षोत्ससर्ज च ते बाणाः कालसङ्काशां राक्षसेन्द्रधनुश्च्युताः हेमपुङ्कारविप्रख्या चक्षुर्दीप्तमिवाम्बरम् ततस्तान् राक्षसोत्सृष्टान् शरौघान् राघवानुजः असम्भ्रान्तः प्रचिच्छेदां निशितैः बहुभिक्षरैः तान् शरान् युधि सम्प्रेक्ष्य निकृतान् रावणात्मजः चुकोप त्रिदिशेन्द्रारे जग्राह निशितं शरम् ससन्धाय महातेजा तं बाणं सहसोत्सृजत् ततः सौमित्रिमायान्तम् आजघानात्सनान्तरे अतिकायेन सौमित्रीं ताडितो युधिवक्षसे शुश्रावरुधिरं तीव्रं मदं मत्त इव द्विपः स चकार तदात्मानं विशल्यं सहसा विभुः जग्राह च शरं तीक्ष्णम् अस्त्रेणापि च सन्दधे आग्नेयेन तदास्त्रेण योजयामास सायकं स जज्वाल तदा बाणो धनुष्यस्य महात्मनः अतिकायोऽपि तेजस्वी सौरमस्त्रं समाददे तेन बाणं भुजङ्गाभं हेमपुङ्खमयोजयत् तदस्तं ज्वलितं घोरं लक्ष्मणः शरमाहितम् अतिकायाय चिक्षेपां कालदण्डमिवान्तकः आग्नेयानाभिसंयुक्तं दृष्ट्वा बाणं निशाचरः उत्ससर्ज तदा बाणं दीप्तं सूर्यास्त्रयोजितम् तावुभावम्बरे बाणा अन्योन्यमभिजग्नतुः
तेजसा सम्प्रदीप्ताग्रौ क्रुद्धाविव भुजङ्गमौ तावन्योन्यं विनिर्दह्य पेततुः पृथिवीतले निरर्चिषौ भस्मकृतौ न भ्राजेते शरोत्तमे ततोऽतिकायः संक्रुद्धः अस्त्रमैषीकमुत्सृजत् तत्प्रचिच्छेद सौमित्रे अस्त्रेण इन्द्रेण वीर्यवान् ऐषीकं निहतं दृष्ट्वा ऋषितो रावणात्मजः याम्येनास्त्रेण संक्रुद्धो योजयामास सायकम् ततस्तदस्त्रं चिक्षेप लक्ष्मणाय निशाचरः वायुव्येन तदस्त्रेण निजघान सरक्मणः अथैनं शरधाराभे दाराभेरिवतो यदः अभ्यवर्षत् स संक्रुद्धो लक्ष्मणो रावणात्मजम् तेति कायं समासाद्य कवचे मध्यभूषिते भग्नाग्रशल्यात् सहसा पेतुर्बाणामहीतले तान्मोघान्न विसम्प्रेक्ष्य लक्ष्मणः परवीरः अभ्यवर्षन् महेषूणां सहस्रेण महायशाः सवृष्यमाणो बाणौघै अतिकायो महाबलः अवध्यकवचः संख्ये राक्षसो नैव बिभ्यथे शरं चाशी विशाकारं लक्ष्मणाय व्यपासृजत् स तेन विद्धः सौमित्रे मर्मदेशे शरेणः मुहूर्तमात्रं निस्संयो अभवत् शत्रुतापनः ततः संज्ञामुपालभ्य चतुर्भिः सायकोत्तमैः निजघानहयान् संख्ये सारथिं च महाबलः ध्वजोऽस्योन्मथनं कृत्वा शरवर्षैररिन्दमः असम्भ्रान्तः स सौमित्रिः तान् शरान् अभिलक्षितान् मुमोच लक्ष्मणो बाणान् वधार्थं तस्य रक्षसः न शशाकरुजं कर्तुं युधि तस्य शरोत्तमः अथैनमभ्युपागम्य वायुर्वाक्यमुवाचः ब्रह्मदत्तवरो केश अवध्यकवचावृतः ब्राह्मेणास्त्रेण विन्द्येनं एष वध्यो हि नान्यथा अवध्य एष अन्येषाम् अस्त्राणां कवची बली ततस्तु वायोर्वचनं निशम्य सौमित्रिरेन्द्रप्रतिमानवीर्यः समाददे बाणममोघवेगं तद्ब्राह्ममस्त्रं सहसा नियोज्य तस्मिन्महास्त्रे तु नियोज्यमाने सौमित्रिणा बाणवरेषिताग्रे दिशश्च चन्द्रार्कमहाग्रहाश्च नभश्च तत्रास चचालचोर्वी तं ब्रह्मणोऽस्त्रेण नियोज्य चापे शरन् सुपुङ्खं यमदूतकल्पं सौमित्रिरिन्द्रारिसुतस्य तस्यां ससर्ज बाणं युधि वज्रकल्पम् तं लक्ष्मणोत्सृष्टम् अमोघवेगं तमापतन्तं ज्वलनप्रकाशं सुवर्णवज्रोत्तमचित्रपुङ्खं तदातिकायः समरे ददर्श तं प्रेक्षमाणः सहसातिकायो जघानबाणैर्निशितैरनेकैः ससायकस्तस्य सुपर्णवेगं तदातिकायस्य जगामपार्श्वम् तमागतं प्रेक्ष्य तदातिकायो बाणं प्रदीप्तान्तककालकल्पं जगानशक्तृष्टे गदाकुटारैः शूलैर्खलैश्चाप्यपि पन्नचेतोऽहं तान्यायुधान्यद्भुतविग्रहाणि
मोघानि कृत्वा सशरोऽग्निदीप्तः प्रगृह्य तस्यैव किरीटजुष्टं ततोऽतिकायस्य शिरो जघार तच्छिरः सशिरस्त्राडं लक्ष्मणेषु प्रपीडितं पपात सहसौ भूमौ शृङ्गं किमवतो यथा तन्तुभूमौ निपतितं दृष्ट्वा विक्षिप्तभूषणं बभूर्व्यतिताः सर्वे हतशेषा निशाचरोऽहं ते विषण्णमुखा दीनोऽहं प्रहारजनितश्रमाहं विनेदुरुच्छैः बहवः सहसा विस्फरैः ततस्ते त्वरितं याता निरपेक्षा निशाचराहं पुरीम् अभिमुखा भीता द्रवन्तो नायके हते प्रहर्षयुक्ता बहवस्तु वानराः प्रबुद्धपद्मप्रतिमाननास्तदा अपूजयन् लक्ष्मणमिष्ठभागिनां हते रिपो भीमबले दुरासदे अतिबलमतिकायमभ्रकल्पं युधि विनिपात्य स लक्ष्मणः प्रहृष्टः त्वरितमथ तदा स रामपार्श्वं कपिनिवहैश्च सुपूजितो जगामाम् अतिबलमतिकायमभ्रकल्पं युधि विनिपात्य स लक्ष्मणः प्रहृष्टः त्वरितमथ तदा स रामपार्श्वं कपिनिवहैश्च सुपूजितो जगामा। इति श्रीमद् रामायणे युद्धकाण्डे एकसप्ततितमः सर्गः। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ओम्।